अथ श्रीहनुमत्पञ्चरत्नं स्तोत्रम्। विताखिलविशेच्छं जातानन्दास्रपुलकमत्यच्छं सीतापतिदूताध्यं वातात्मजमध्यभावये हृदम्। तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम्। शम्बरवैरीसरातिगम्बूजदलविपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकं वलम्बे। दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्ति दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः। वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम्। एतत् पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भोक्त्वा श्रीरामभक्तिभाग् भवति। विताखिलविशेच्छं जातानन्दास्रपुलकमत्यच्छं सीतापतिदूताध्यं वातात्मजमध्यभावये हृदम्। तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम्। शम्बरवैरीसरातिगम्बूजदलविपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकं वलम्बे। दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्ति दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः। वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम्। एतत् पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भोक्त्वा श्रीरामभक्तिभाग् भवति। विताखिलविशेच्छं जातानन्दास्रपुलकमत्यच्छं सीतापतिदूताध्यं वातात्मजमध्यभावये हृदम्। तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम्। शम्बरवैरीसरातिगम्बूजदलविपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकं वलम्बे। दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्ति दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः। वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम्। एतत् पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भोक्त्वा श्रीरामभक्तिभाग् भवति। विताखिलविशेच्छं जातानन्दास्रपुलकमत्यच्छं सीतापतिदूताध्यं वातात्मजमध्यभावये हृदम्। तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम्। शम्बरवैरीसरातिगम्बूजदलविपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकं वलम्बे। दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्ति दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः। वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम्। एतत् पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुक्त्वा श्रीरामभक्तिभाग् भवति। विताखिलविशेच्छं जातानन्दास्रपुलकमत्यच्छं सीतापतिदूताढ्यं वातात्मजमध्यभावये हृदम्। तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम्। शम्बरवैरीसरातिगम्बूजदलविपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकं वलम्बे। दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्ति दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः। वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम्। एतत् पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुक्त्वा श्रीरामभक्तिभाग् भवति। विताखिलविशेच्छं जातानन्दास्रपुलकमत्यच्छं सीतापतिदूताढ्यं वातात्मजमध्यभावये हृदम्। तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम्। शम्बरवैरीसरातिगम्बूजदलविपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकं वलम्बे। दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्ति दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः। वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम्। एतत् पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुक्त्वा श्रीरामभक्तिभाग् भवति। विताखिलविशेच्छं जातानन्दास्रपुलकमत्यच्छं सीतापतिदूताढ्यं वातात्मजमध्यभावये हृदम्। तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम्। शम्बरवैरीसरातिगम्बूजदलविपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकं वलम्बे। दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्ति दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः। वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम्। एतत् पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुक्त्वा श्रीरामभक्तिभाग् भवति। विताखिलविशेच्छं जातानन्दास्रपुलकमत्यच्छं सीतापतिदूताध्यं वातात्मजमध्य भावये हृदम्। तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम्। शम्बरवैरीसरातिगम्बूजदलविपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकं वलम्बे। दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्ति दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः। वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम्। एतत् पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुक्त्वा श्रीरामभक्तिभाग् भवति। विताखिलविशेच्छं जातानन्दास्रपुलकमत्यच्छं सीतापतिदूताध्यं वातात्मजमध्य भावये हृदम्। तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम्। शम्बरवैरीसरातिगम्बूजदलविपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकं वलम्बे। दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्ति दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः। वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम्। एतत् पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुक्त्वा श्रीरामभक्तिभाग् भवति। विताखिलविशेच्छं जातानन्दास्रपुलकमत्यच्छं सीतापतिदूताध्यं वातात्मजमध्य भावये हृदम्। तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम्। शम्बरवैरीसरातिगम्बूजदलविपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकं वलम्बे। दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्ति दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः। वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम्। एतत् पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुक्त्वा श्रीरामभक्तिभाग् भवति। विताखिलविशेच्छं जातानन्दास्रपुलकमत्यच्छं सीतापतिदूताध्यं वातात्मजमध्य भावये हृदम्। तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम्। शम्बरवैरीसरातिगम्बूजदलविपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकं वलम्बे। दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्ति दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः। वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम्। एतत् पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुक्त्वा श्रीरामभक्तिभाग् भवति। इति श्री मच्छंकर भगवतः कृतौ श्री हनुमत् पञ्चरत्नं स्तोत्रं सम्पूर्णम्।